प्रधानमंत्री सूच्यौषधीकरणाभियानस्य प्रगतिं समीक्षितुम् आकारितवान् एकम् उच्चस्तरीयम् उपवेशनं। मोदिना अस्मिन् सप्ताहे सूच्यौषधीकरणस्य प्रगतिम् आलक्ष्य सन्तोषः प्रकाशितः। देशे गतेषु 6 दिनेषु प्रायः 3,77 लक्षं च जनाः सूच्यौषधं प्राप्तवन्तः। केन्द्रशासनेन शीर्षन्यायालयः ज्ञापितः जाइडस काडिला इत्यनेन भारतीय समवायेन विकसितं नूतनं कोरोना सूच्यौषधम् अचिरम् एव 12तः 18 वयोवर्गस्य किशोरेभ्यः भविष्यति उपलब्धम्। उत्तरप्रदेशस्य कानपुर जनपदे राष्ट्रपतेः रामनाथ कोविन्दस्य तदीये पैतृकग्रामे भविष्यति नागरिकाभिनन्दनम्। राष्ट्रपतिः स्वस्य गृहराज्यस्य ऐतिहासिकं यात्रावसरे अनेकेषु समारोहेषु करिष्यति सहभागम्। प्रधानमन्त्री नरेन्द्र मोदी आकाशवाणी दूरदर्शनयोः मासिकस्य मन की बात कार्यक्रमस्य 78तमे संस्करणे मनोगतं प्रकाशयिष्यति। आकाशवाण्याः दूरदर्शनस्य च सर्वाभिः वाहिनीभिः अद्य प्रातः 11 वादने भविष्यति कार्यक्रमस्य प्रसारणम्। अपि च अन्ताराष्ट्रियवार्तासु ब्रिटेन देशस्य स्वास्थ्यमन्त्री मैट हैनकॉक कोविड नियमानां तथोक्तम् उल्लङ्घनम् अभिलक्ष्य पदत्यागं कृतवान्। साजिद जाविदः नूतनः स्वास्थ्यमन्त्री। अभिषेक वर्मा पेरिस लक्ष्यवेध विश्वचषक स्पर्धा मालिकायां स्वर्णपदकं विजित्य इतिहासं रचितवान्। कम्पाउण्ड इट्वेनन् चक्रे अमेरिकायाः क्रिस् शेफः पराजितः। अभिवादये, अहमस्मि हेमलता। अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेऽस्मिन्। अथ वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी सूच्यौषधीकरणस्य प्रगतिसमीक्षायै उच्चस्तरीय समुपवेशनं कृतवान्। अधिकारिभिः देशे सूच्यौषधीकरणप्रगतौ प्रधानमन्त्रिणः समक्षं विस्तृत प्रस्तुतीकरणं कृतम्। प्रधानमन्त्री मोदी अस्मिन् सप्ताहे सूच्यौषधीकरणगतौ सन्तोषं व्यक्तीकुर्वन् आह गतिवर्धनं महत्वाधायि अस्ति। प्रधानमन्त्री इदमपि कथितवान् यत् ईदृशानां देशानां सहायतायै प्रयासाः स्युः यैः कोविन् प्लेटफॉर्म इत्येतद्रूपे भारतस्य समृद्ध तकनीक विशेषज्ञताम् अनुरागः दर्शितः। केन्द्रशासनेन शीर्षन्यायालयः ज्ञापितः जाइडस काडिला इत्यनेन भारतीय समवायेन विकसितं नूतनं कोरोना सूच्यौषधम् अचिरमेव 12तः 18 वयोवर्गस्य किशोरेभ्यः भविष्यति उपलब्धम्। कोरोनां विरुध्य देशः संघर्षरतः अस्ति। सूच्यौषधाभियानस्य गतिः अनुदिनं वर्धते। राष्ट्रव्यापिनः कोविड रोधी सूच्यौषधीकरणाभियानस्य अन्तर्गतम् अधुनावधि 32 कोट्यधिकाः जनाः सूच्यौषधं प्राप्तवन्तः। गतसायं 7 वादने यावत् प्रायः 58 लक्षं 10 सहस्रं च लाभार्थिनः कोविड प्रतिरोधी सूच्यौषधं प्राप्तवन्तः। केन्द्रीय स्वास्थ्य मन्त्रालयस्य अनुसारि शनिवासरे 18तः 44तः वयोवर्गस्य प्रायः 36 लक्षं 68 सहस्रं च जनाः कोविड रोधी सूच्यौषधस्य प्रथमां मात्रां प्राप्तवन्तः। अपरतः 1 लक्षं 14 सहस्रं च जनाः सूच्यौषधस्य द्वितीयां मात्रां प्राप्तवन्तः। प्रधानमन्त्री सूच्यौषधीकरणाभियानस्य प्रगतिं समीक्षितुम् एकम् उच्चस्तरीयम् उपवेशनम् आकारितवान्। श्रीमता मोदिना अस्मिन् सप्ताहे सूच्यौषधीकरणस्य प्रगतिम् अभिलक्ष्य सन्तोषः प्रकाशितः। सबलम् उक्तं च यत् गतौ भूयोऽपि वृद्धिः आवश्यकः अस्ति। तेन उक्तं यत् एतत् सुनिश्चितव्यं यत् परीक्षणस्य गतिः न कथमपि मन्दा भवेत्, यतो हि परीक्षणं कस्यापि क्षेत्रस्य एधमान संक्रमणस्थितेः ज्ञानाय तद्रोधनाय च कश्चित् महत्वपूर्णः प्रकल्पः अस्ति। अत्र ध्यानास्पदमस्ति यत् देशे गतेषु 6 दिनेषु प्रायः 3,77 लक्षं च जनाः सूच्यौषधं प्राप्तवन्तः। इयं संख्या मलेशिया, सऊदी अरब, कनाडा सदृशानां देशानां जनसंख्यातः अपि अधिका अस्ति।
कोरोना विषाणोः एव अन्यः भीषणप्रकारः डेल्टा इति देशस्य बहुषु राज्येषु सम्प्राप्तः। महाराष्ट्र, दिल्ली, केरल, पश्चिमबंगाल, आंध्रप्रदेश, छत्तीसगढ़, ओडिशा, तेलंगाना राज्येषु च अस्य विषाणोः 50 रोगिणः इदानीं पर्यन्तं समागताः। यद्यपि चिकित्साः कथयन्ति यत् भारते निर्मितसूच्यौषधद्वयमपि अस्योपरि प्रभावितम्, अतः चिन्तनीया नास्ति स्थितिरिति। स्वास्थ्य विभाग संबद्ध विशेषज्ञैः डीडी वाहिन्याः आरोग्य भारते इति विशेषकार्यक्रमे कथितं यत् डेल्टा प्लस इत्यस्य संभावना भारते नास्ति, यतोहि सूच्यौषधं प्रभावी रूपेण कार्यं करोति। तो डेल्टा प्लस वेरिएंट अभी जो सर्कुलेशन है, इट इज नॉट द डोमिनेंट सर्कुलेटिंग स्ट्रेन, तो ये कहना ठीक नहीं रहेगा कि डेल्टा प्लस के कारण वेव आएगी। अगर वेव आएगी तो हमारे व्यवहार के कारण आएगी। अगर हम कोविड अप्रोप्रिएट बिहेवियर नहीं अपनाएंगे तो हम वायरस को फैलने देंगे, चाहे वो डेल्टा प्लस हो या डेल्टा हो या कोई और भी वेरिएंट हो, और उसके कारण वेव जरूर आएगी और जल्दी आएगी। अगर हम ये सब कुछ करेंगे तो हम फिर तीसरी वेव को रोक सकते हैं, उसको डिले कर सकते हैं, या उसका इतना ज्यादा इफेक्ट नहीं होगा। प्रधानमंत्री नरेंद्र मोदी अयोध्या विकास योजनां समीक्षितवान्। उत्तरप्रदेशस्य अधिकारिभिः एतत् सम्बद्धा एका प्रस्तुतिः विहिता, यत्र अयोध्यायाः विकासस्य विभिन्नपक्षाः प्रदर्शिताः। अयोध्यायाः विकासस्य परिकल्पना आध्यात्मिककेन्द्रत्वेन, वैश्विकपर्यटनकेन्द्रत्वेन, स्थायी उन्नतनगरत्वेन च क्रियते। उपवेशने विमानपत्तनस्य, रेलस्थानकानां विस्तारस्य, बस् स्थानकानां, मार्गाणां, राजमार्गाणां, अनेकासां च विभिन्नानां आधारभूतपरियोजनानां च विषये चर्चा जाता। समीक्षावधौ भविष्यत्कालिकस्य नवनगरनिर्माणस्य विषये अपि विचारणा अभवत्। अत्र नगरे श्रद्धालूनां कृते वाससुविधाः, आश्रमाः, मठाः, वसतिगृहाणि, विभिन्नराज्यभवनानि भविष्यन्ति। अत्र पर्यटनसहायताकेन्द्रस्य, विश्वस्तरीयस्य संग्रहालयस्य च निर्माणं भविष्यति। प्रधानमन्त्री अवदत् यत् अयोध्या तादृशी नगरी अस्ति या प्रत्येकस्य भारतीयस्य सांस्कृतिकचेतनायाम् अंकिता अस्ति। प्रधानमन्त्री नरेंद्र मोदी मासिक रेडियो कार्यक्रमस्य 78तम श्रृंखलायाम् अद्य प्रातः 11 वादने आकाशवाणीतः मन की बात इति कार्यक्रमे स्वविचारान् स्थापयिष्यति। आकाशवाणी दूरदर्शनयोः सरलप्रसारणं भविष्यति। आकाशवाणी समाचारस्य पटले www.news.onai.com अथ च न्यूज़ ऑन एयर इत्यत्रापि उपलब्धं भविष्यति। क्षेत्रीयभाषासु अयं कार्यक्रमः रात्रौ श्रोतुं शक्यते। रक्षामन्त्री राजनाथ सिंह अद्यतः दिनत्रयस्य लद्दाख यात्रायै गच्छति। रक्षामन्त्री कार्यालयेन ज्ञापितं यत् असौ लद्दाखे सीमामार्ग संगठनद्वारा निर्मित मूलभूत प्रारूप परियोजनानाम् उद्घाटनं करिष्यति। अथ च सैनिकैः अपि वार्ताः विधास्यति। पूर्वी लद्दाखे सैन्यसज्जा सुरक्षा स्थितिमपि निरीक्षिष्यति। कृषि विधेयकेषु कृतेषु संशोधनेषु भ्रमस्थिति कारणात् कतिपयानि कृषक संघटनानि दिल्ली सीमासु विरोध प्रदर्शनरतानि सन्ति। कृषक आन्दोलनस्य सप्तमासपूर्तेः अवसरे आन्दोलनकारिभिः कृषकैः अखिले अपि देशे राजभवनेभ्यः, उपराज्यपालसचिवालयेभ्यः च बहिः प्रदर्शनानि कृत्वा ज्ञापनपत्राणि प्रदत्तानि। अत्रावसरे कृषकैः उद्दण्डतापूर्वकं विधिव्यवस्थायाः, कोरोना नियमानां च पूर्णतया अवहेलना कृता। कृषकाणाम् आर्थिकस्थितिः उत्तमा भवेत् इत्येतद् उद्दिश्य गतवर्षे केन्द्रशासनेन कृषिविधेयकेषु परिष्काराः कृताः, परञ्च तदनन्तरं कतिपयानि कृषकसङ्घटनानि भ्रमस्थितिम् उत्पाद्य प्रशासनं विरुध्य आन्दोलनरतानि सन्ति।
सभी किसान यूनियंस के लोगों को कहना चाहता हूँ कि उनको अपना आंदोलन समाप्त करना चाहिए। भारत सरकार ने 11 दौर की बातचीत उनके साथ की है। इन कानूनों के समर्थन में देश का बहुत बड़ा हिस्सा खड़ा हुआ है, लेकिन फिर भी किसान यूनियन को कानून के किसी भी प्रावधान पर कोई आपत्ति है तो भारत सरकार उन्हें सुनने के लिए भी तैयार है, चर्चा करने के लिए तैयार है और निराकरण करने के लिए तैयार है। विदेश मंत्री डॉक्टर सुब्रमण्यम जयशंकरः ग्रीस देशस्य प्रधानमन्त्रिणा कीरियाकोस मित्सोताकिसेन विदेशमन्त्रिणा निकोस डेनडियासेन च साकं सम्भाषितवान्। उभाभ्यां पक्षाभ्यां पारस्परिकसम्बन्धानां सुदृढीकरणाय विस्तरं चर्चितम्। मन्त्रिभिः अनेकेषु क्षेत्रेषु वर्तमानसहयोगम् अभिलक्ष्य सन्तोषः प्रकटितः। एषु क्षेत्रेषु व्यापारः, निवेशः, विज्ञानं, प्राविधिकी, संस्कृतिः, शिक्षा, जनसम्पर्क क्षेत्राणि च समाविशन्ति। भारत ग्रीस देशौ एतत् क्षेत्रेषु भूयोऽपि सहयोगं वर्धयितुं सुगपत् कार्याणि अनुष्ठातुं च सहमतौ जातौ स्तः। अमेरिका देशस्य राष्ट्रपतिः जो बाइडेनः शुक्रवासरे अफगानिस्तानस्य राष्ट्रपतिम् अशरफ गनीम तस्य पूर्वराजनीतिक प्रतिद्वन्द्विनम् अब्दुल्लां च मेलितवान्। 20 वर्षाणां युद्धानन्तरम् अमेरिकीय सैन्यबलानां प्रत्यावर्तनमार्गः सम्प्रति उद्घटितः अस्ति। एतत् अभिलक्ष्य अमेरिका प्रत्यक्षरूपेण अफगानिस्तानस्य शासनं सम्प्रति समर्थयति। विद्रोही संघटनेन तालिबानेन सह संवादः प्रवर्तनाय यथाशक्ति प्रयत्नं च करोति। ध्यानास्पदं तथ्यमिदं यत् बाइडनः गनी अब्दुल्ला च इदं प्रथमतया भाषितवन्तः। ब्रिटेन देशस्य स्वास्थ्यमन्त्री मैट हैनकॉकः कोविड नियमानां तथोक्तम् उल्लङ्घनम् अभिलक्ष्य पदत्यागं कृतवान्। साजिद जाविदः नूतनः स्वास्थ्यमन्त्री। वार्ता संस्करणमेतत् सम्पद्यते। अधुना अभिनववार्ताभिः पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।